इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी श्वः महाराष्ट्र गोवा नगरयोः यात्रां विधास्यति। मडग्रामे 37तमं राष्ट्रिय क्रीडानाम् उद्घाटनं विधास्यति। श्रीलंकादेशेन भारतं सहित 7 देशानां नागरिकान् निःशुल्क वीजा प्रदानस्य निर्णयः स्वीकृतः। चीनस्य हांगझौ इत्यत्र एशियाई पैरा क्रीडायां भारतेन अधुना यावत् 15 स्वर्णं 20 रजतं 23 कांस्य पदकैः समेत्य 58 पदकानि विजितानि। अपि च आईसीसी क्रिकेट विश्व चषक प्रतिस्पर्धायां ऑस्ट्रेलिया नीदरलैंडयोः मध्ये द्वन्द्वं दिल्ल्यां सम्प्रति प्रचलति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी श्वः महाराष्ट्र गोवा नगरयोः यात्रां विधास्यति। श्री मोदी तृतीय प्रहरे महाराष्ट्रस्य अहमदनगरे शिरडी इत्यत्र गमिष्यति, यत्र सः साई समाधि मन्दिरे पूजा दर्शनं च करिष्यति। सः साई मन्दिरे नवदर्शन पंक्ति भवनस्य उद्घाटनम् अपि विधास्यति। नवदर्शन पंक्ति भवनम् अत्याधुनिक सुविधाभिः युक्तं वर्तते, यस्मिन् श्रद्धालूनां कृते प्रतीक्षालयस्य व्यवस्थापि वर्तते। अस्य भवनस्य आधारशिलां 18अधिक-2000 वर्षे अक्टूबर मासे प्रधानमन्त्रिणा कृतम् आसीत्। प्रधानमन्त्री नीलवाण्डे बान्धे जलपूजनं विधास्यति। बन्धेन सम्बद्धाः कुल्या-जालस्य लोकार्पणं करिष्यति। सः शिरडी इत्यत्र 75 अरब रूप्यकात्मकी विभिन्न विकास परियोजनानां लोकार्पणं करिष्यति। आधारशिलापि संस्थापयिष्यति। एताः परियोजनाः स्वास्थ्य, रेल, मार्ग, तैल, वातीन्धनेन सम्बद्धाः सन्ति। प्रधानमन्त्री नमो शेतकारी महासम्मान निधि योजनायाः शुभारम्भं करिष्यति। अनेन महाराष्ट्रे प्रधानमन्त्री किसान सम्मान निधेः 87 लक्षाधिक लाभार्थिनां लाभं भविष्यति। श्वः सायं प्रधानमन्त्री गोवा नगरे भविष्यति, यत्र सः मडग्रामस्थ पंडित जवाहरलाल नेहरू क्रीडाङ्गणे 37तमं राष्ट्रिय क्रीडानाम् उद्घाटनं विधास्यति। सः अस्मिन् अवसरे क्रीडकान् अपि सम्बोधयिष्यति। राष्ट्रिय क्रीडानाम् आयोजनं गोवायां प्रथमं वारम् आयोजयिष्यते। क्रीडा कार्यक्रमः 26 अक्टूबरात् आरभ्य 9 नवम्बरं यावत् आयोक्ष्यते। श्रीलंकादेशेन एकं प्रायोगिक परियोजनायाः अंशानुरूपे भारतं सहितं 7 देशानां नागरिकान् निःशुल्क वीजा प्रदानस्य निर्णयः स्वीकृतः। श्रीलंका मन्त्रिमण्डलेन भारत, चीन, रूस, मलेशिया, जापान, इंडोनेशिया, थाईलैंड देशानां पर्यटकानां कृते वीजा निःशुल्कम् एव प्रदानस्य प्रस्तावं स्वीकृते प्रदत्ता। श्रीलंकायाः पर्यटन मन्त्री हरिन फर्नांडो इत्यनेन उक्तं प्रायोगिक परियोजना मार्च 20-24-31 दिनाङ्कं यावत् उपलब्धो भविष्यति। राष्ट्रपतिः जगदीप धनखडः उक्तवान् यत् बहु आवश्यकं सामाजिक परिवर्तनम् आनेतुं ज्ञान शिक्षा च सर्वाधिक प्रभावी परिवर्तन तन्त्रम् अस्ति। अद्य दिल्ल्याः भारतीय प्रौद्योगिक संस्थानस्य छात्रान् सम्बोधयता सः अवदत् यत् विगतेषु वर्षेषु शिक्षायाः विषये गभीराः प्रयासाः अधिकं ध्यानं च प्रदत्तम् अस्ति। सः अवदत् अद्यत्वे भारतीय प्रौद्योगिकी संस्थानाः देशे बहुप्रतिष्ठिताः सन्ति। धनखड महोदयः आशां प्रकटितवान् यत् भारतं 30-2000 वर्षपर्यन्तं तृतीया बृहत्तमा वैश्विक अर्थव्यवस्था भविष्यति। राष्ट्रपतिः अवदत् अद्य सम्पूर्णस्य विश्वस्य आशा अपेक्षा च भारतेन अस्ति। सः अवदत् भारतेन अनेकेषु विषयेषु विश्वं मार्गं प्रदर्शितम्। सः अवदत् यत् न्यायिक निर्णय निर्माणे कृत्रिम बुद्धिः प्रदातुं
दिल्ल्याः भारतीय प्रौद्योगिकी संस्थानस्य प्रभावशालिनी भूमिकां निर्वहितुं शक्नोति। उपराष्ट्रपतिः छात्रान् आग्रहं कृतवान् यत् ते सर्वदा राष्ट्रं प्रथमस्थाने स्थापयन्तु इति। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय जनजातीय कार्यमन्त्री अर्जुन मुंडा अद्य सायं गुजरातस्य अहमदाबादे राष्ट्रीय जनजातीय उत्सवः आदि महोत्सवस्य उद्घाटनं करिष्यति। भव्य कार्यक्रमस्य आयोजनं भारतीय जनजातीय सहकारी विपणन विकास परिसंघः ट्राइफेड इत्यनेन कृतम् अस्ति। आदि महोत्सवः वस्त्रापुरे अहमदाबाद हाटेत्यत्र अद्यारभ्य नवंबर 30 दिनांकं यावत् आयोजयिष्यते। बंगखान्त्योपरि ह्यूमन इत्याख्यः तीव्र झंझावातः प्रतिहोरा 17 किलोमीटर परिमितात् वेगेन प्रायः उत्तरपूर्वी दिशि गत्वा दुर्बलम् अभवत्। चक्रवातोऽयं गतरात्रौ चित्तगोङ्गस्य दक्षिणदिशि बांग्लादेश तटं पारं गतम्। अद्य एवं श्वः मिजोरम, त्रिपुरा, नागालैंड, मणिपुर, पूर्वारुणाचल प्रदेशयोः उपरि न्यूनतः मध्यमा वृष्ट्याः संभावना वर्तते। मणिपुरस्य मुख्यमंत्री एन वीरेन सिंहः अद्य 15 जनानां दलं हरितध्वजं प्रदर्शितवान्, ये मृत्तिका तण्डुलैः सह दिल्लीं प्रेषिताः सन्ति। मणिपुरस्य 16 जनपदानां मृत्तिका तण्डुलाश्च संगृहीताः सन्ति। एतानि वस्तूनि नवदिल्ली नगरस्य अमृतवाटिकायां संस्थापयिष्यन्ति। अद्य प्रातः इम्फाले ध्वज प्रदर्शन समारोहे मन्त्रिणः, विधायकाः, शीर्षस्थाः नागरिकाः, आरक्षि दलस्य अधिकारिणश्च उपस्थिताः आसन्। एकं राष्ट्रम् एकं मतदानं समितेः द्वितीयम् उपवेशनम् अद्य नवदिल्ल्याम् आयोजयिष्यते। पूर्वराष्ट्रपतिः रामनाथ कोविन्दस्य अध्यक्षतायाम् 8 सदस्यानां समितिः लोकसभायाः राज्य विधानसभायाः निर्वाचनं सममेव कारयितुं विषयस्यावलोकनं करिष्यति। समितिः भारतस्य संविधानान्तर्गतं वर्तमान अवरूपस्य अन्य संवैधानिक प्रावधानानां दृष्टिगतम् आवेदनं करिष्यति। चीनस्य हांगझौ इत्यत्र एशियाई पैरा क्रीडायां भारतेन अधुना यावत् 15 स्वर्णं, 20 रजतं, 23 कांस्यपदकैः समेत्य 58 पदकानि विजितानि। चीनस्य हांगझौ नगरे एशियाई पैरा क्रीडायां भारतस्य पैरा एथलीट क्रीडकानाम् उत्कृष्ट उपार्जनानां कृते प्रधानमन्त्री नरेन्द्र मोदी अद्य वर्धापनानि प्रदत्तवान्। अद्य पुरुषाणां F-64 इति भालाक्षेपकः सुमित अंटिलः कीर्तिमानं रचितवान्। पुरुषाणां जैवलिन थ्रो F-37 इति स्पर्धायां भालाक्षेपकः हनिः, पुरुषाणां 1500 परिमितं यावत् T11 इति अन्तिमस्पर्धायां धावकः अंकुर धामा च स्वर्णपदकानि विजितवन्तः। प्रधानमन्त्री तेषाम् अदम्य भावनायाः कौशलस्य च प्रशंसा विहितवान्। अन्ते मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी श्वः महाराष्ट्र गोवा नगरयोः यात्रां विधास्यति। मडग्रामे 37तमं राष्ट्रिय क्रीडानाम् उद्घाटनं विधास्यति। श्रीलंका दलेन भारतं सहित 7 देशानां नागरिकान् निःशुल्क वीजा प्रदानस्य निर्णयः स्वीकृतः। चीनस्य हांगझौ इत्यत्र एशियाई पैरा क्रीडायां भारतेन अधुना यावत् 15 स्वर्णं, 20 रजतं, 23 कांस्यपदकैः समेत्य 58 पदकानि विजितानि। अपि च आईसीसी क्रिकेट विश्वचषक प्रतिस्पर्धायां ऑस्ट्रेलिया नीदरलैंडयोः मध्ये द्वन्द्वं दिल्ल्यां सम्प्रति प्रचलति। इति वार्ताः।